अथ श्रीदशमहाविद्यास्तोत्रम्। श्रीपार्वत्युवाच। नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो। श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात्। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो। कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं। मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षैधायकं। श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच। दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं। मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं। शमशानसाधनं योनि साधनं ब्रह्मसाधनं। क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं। तव प्रसादाद्देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि। नमस्ते कालिके काला महाभयविनाशिनि। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं। जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां। हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं। उग्राम् उग्रमयीम् उग्रा तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्याम् आद्यगुरोराद्याम् आद्यनाथप्रपूजितां। श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां। शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां। सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं। कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूमां च बगलामुखीं। सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं। पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे। शुक्रे निशिगते स्तोत्रं। पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती सदा। बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्याम् आद्यगुरोराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं। कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूमां च बगलामुखीं। सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवञ्च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि। तन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तव पाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी। भैरवी छिन्नमस्ता च विद्या धूमवती सदा। बगला सिद्धविद्या च मतङ्गी कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं। जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां। हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम्। उग्राम् उग्रमयीमुग्रा तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्याम् आद्यगुरोराद्याम् आद्यनाथप्रपूजितां। श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां। शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां। सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं। कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूमां च बगलामुखीं। सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं। पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे। शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने। निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी। भैरवी छिन्नमस्ता च विद्या धूमवती सदा। बगला सिद्धविद्या च मतङ्गी कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्रा ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्याम् आद्यगुरोराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्याधूमवती सदा। बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्रा ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्याम् आद्यगुरोराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्याधूमवती सदा बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्रा ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्याम् आद्यगुरोराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्याधूमवती सदा बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यां आद्यगुरोराद्यां आद्यनाथ प्रपूजितां श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूमां च बगलामुखीं। सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती सदा। बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यां आद्यगुरोराद्याम् आद्यनाथ प्रपूजितां श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवञ्च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्याधूमवती सदा बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काला महाभयविनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्याम् आद्यगुरोराद्याम् आद्यनाथ प्रपूजितां श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवञ्च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती सदा बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काला महाभयविनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्राम् उग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्याम् आद्यगुरोराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गां धनदां मन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती सदा बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीमुण्डमाला तन्त्रोक्तं पञ्चदशपटलान्तर्गतं दशमहाविद्या स्तोत्रम्।